कोऽपि वक्तुम् इच्छति वा? अहं करोमि प्रार्थनाश्लोकम्। महोदय। अस्तु महोदय। वक्रतुण्ड महाकाय सूर्यकोटिसमप्रभ निर्विघ्नं कुरु मे देव सर्वकार्येषु सर्वदा। सरस्वती नमस्तुभ्यं वरदे कामरूपिणि विद्यारम्भं करिष्यामि सिद्धिर्भवतु मे सदा। गुरुर्ब्रह्मा गुरुर्विष्णुर्गुरुर्देवो महेश्वरः गुरुः साक्षात् परं ब्रह्म तस्मै श्रीगुरवे नमः। ॐ सहना भवतु सहनौ भुनक्तु सह वीर्यं करवावहै तेजस्विनावधीतमस्तु मा विद्विषावहै। ॐ शान्ति शान्ति शान्तिः। धन्यवादः महोदय। अस्तु, क्षम्यतां, म्यूट् मध्ये आसीत्। अस्तु, अहं स्वपरिचयं प्रारम्भं करोमि। मम नाम कृत्तिका। अहं केलिफोर्निया राज्ये सान् फ्रान्सिस्को नगरस्य समीपे वसामि। 6 वर्षेभ्यः पूर्वं मम संस्कृतपठनस्य यात्रा आरब्धा। संस्कृतभारत्याः एकः कार्यक्रमः अस्ति आन्लैन् द्वारा, साफल् इति नाम, संस्कृत एस् फारिन् लैङ्ग्वेज्। तस्मिन् कार्यक्रमे अहं वर्षद्वयं पाठितवती। अर्षसेवाकेन्द्रे अपि किञ्चित् वर्षेभ्यः पूर्वम् अहं पठितवती। इदानीम् अत्र केवलं पाठनार्थं न, पठनार्थमपि अस्मि। अतः वयं सर्वे मिलित्वा पठिष्यामः। तावदेव मम पक्षात्। धन्यवादः। का वक्तुम् इच्छति स्वपरिचयं? मम नाम रुक्मिणी। अहमपि सान् फ्रान्सिस्को नगरस्य समीपे वसामि। My Samskrita Yatra very many years, but I stopped in the middle. So anyway, for the past 3 years, through Harsha Seva Kendra, अपि च व्योमा क्लास् मध्ये अहं पठामि। धन्यवादः महोदय। अग्रे। मम नाम राजश्री। महोदय सम्यक् न श्रूयते। अत्र किञ्चित् लाग् अस्ति। राजश्री भगिनी वदति वा? वदतु भगिनी। कस्य ध्वनौ भगिनी? राजश्री महोदय, भवती वदति वा स्वपरिचय? मम नाम राजश्री। अहं वर्षत्रयं सह संस्कृतं पठामि। इदानीं संस्कृतभारत्याः कोविड परीक्षायां प्रिपेरिंग फॉर कोविड। अस्तु, कोविड परीक्षायार्थं भवती प्रयत्नं करोति, नो चेत् सिद्धा भविष्यति, तस्य कार्यं प्रचलति। अस्तु अस्तु, अस्तु महोदय, धन्यवादः। अग्रे। मम नाम सुधा। अहं हैदराबाद नगरे वसामि। I'm a retired teacher. My Samskrita Yatra is 3 years old, and I'm preparing for COVID exam. अस्तु, धन्यवादः।
धन्यवादः। मधुमती महोदय। मम नाम मधुमती, अहं चेन्नैनगरे वसामि। वेदान्तं पठनी पठितुम् इच्छामि, अतः अहं संस्कृतभाषामपि पठन् अस्ति, संस्कृतभाषां पठन् अस्ति। कोविद परीक्षा जनवरी मासे लेखिष्यामि, अतः वयं प्रयत्नं कुर्वन् सन्ति। धन्यवादः। कुर्वन्ति। अस्तु अस्तु, सम्यक्। चैत्रा महोदय। हरि ओम् भगिनि, मम नाम चैत्रा इति। अहं बेङ्गळूरुनगरे वसामि। मूलतः अहं वास्तुशिल्पी अस्मि, किन्तु तस्य प्राक्टिस् तु किमपि न कुर्वती अस्मि। तत्तु इदानीं तु मम इच्छा तु संस्कृतपठने एव अस्ति। अहम् आयुर्वेदशास्त्रम् अपि पठन्ती अस्मि। तस्मिन् विषये अग्रे पठितुम् एतस्य ज्ञानम् आवश्यकम् अस्ति, अतः एव संस्कृत अध्ययनं किं वदामि तद् कण्टिन्यू कुर्वती अस्मि। अहं गतवर्षे अहं कोविद समाप्य कर्णाटकसंस्कृत विश्वविद्यालये काव्यशास्त्रमपि समापितवती। इदानीं साहित्यशास्त्रं पठन्ती अस्मि। सम्यक्, अस्तु भगिनि, धन्यवादः। बालानां कृते अपि अहं सरला परीक्षार्थम् अपि अहं बालानां कृते पाठितवती। इदानीम् अस्मिन् वर्षे अपि पाठयन्ती अस्मि। अस्तु अस्तु, सम्यक्, धन्यवादः। जयप्रिया महोदये। प्रशान्त् महोदय, भवान् स्वपरिचयं करोति वा? मम नाम प्रशान्त्, अहं माद्रिद् नगरे स्पेन् देशे वसामि। अहं संस्कृतं पठितुम् इच्छामि। धन्यवादः। जयप्रिया महोदय, भवती अस्ति वा? आम्, अहम् अस्ति महोदय। मम नाम जयप्रिया, अहं भारतदेशे वसामि। अहं कोविद छात्रा। अहं संस्कृतव्याकरणं पठितुम् इच्छामि भगिनि। अस्तु अस्तु महोदय, धन्यवादः। सर्वे अपि कृपया म्यूट् कुर्वन्तु। यदा किमपि प्रश्नः अस्ति, संशयः अस्ति चेत् तस्मिन् समये अन्म्यूट् कृत्वा पृच्छन्तु। धन्यवादः। अस्तु, गतसप्ताहे वयं किं किं पठितवन्तः? किमपि संशयः अस्ति वा? गतवर्गे वयं गणस्य विषये, दशगणानां विषये पठितवन्तः। तत्र किमपि संशयः अस्ति वा? नो चेत् वयम् अग्रे सरेम। महोदये, द्वादिगणे आविकरणप्रत्यय अस्ति। आयोजनीये this mud becomes modati, but in tudadihi avikarana pratyaya asti, nud remained nudati.
It did not become nodati. आम् अत एव द्वादिगणे गुणः भवति, तत्रैव भेदः अस्ति। यद्यपि अत्र विकरणप्रत्ययः अकारः एव द्वादिगणे तुदादिगणे अपि, किन्तु भेदः वयं कथं ज्ञातुं शक्नुमः, कुत्र द्वादिः कुत्र तुदादिः इति। द्वादिगणे गुणः भवति, तुदादिगणे न भवति। किन्तु अत्र उपदा अकार तस्मिन् विषये अहम् अनन्तरं वदामि। इदानीम् एतत् जानन्तु, तत्र द्वादिगणे गुणः भवति, तुदादिगणे गुणः न भवति। तते सः एव मुख्यभेदः द्वयोः गणयोः मध्ये। भगिनी, सर्वेषां धातूनां गुणवर्धनः भवति वा? कथम् एतत् किञ्चित् वक्तुं शक्यते वा? सर्वमपि वयं पठिष्यामः अद्य, तस्मिन् विषये वयं पठिष्यामः। अस्तु। अत्र विकरणप्रत्ययः, तस्य विग्रहवाक्यं यः प्रत्ययः तिङन्तस्य अथवा क्रियापदस्य रूपस्य विकरणं परिवर्तनं करोति सः एव विकरणप्रत्ययः। अग्रिमे स्लैड् मध्ये अस्ति, किन्तु इदानीमेव अहं वदामि। अतः विकरणप्रत्ययः इत्युक्ते वयं विशिष्टकार्यं करोति इति न वक्तुं शक्नुमः। किमर्थं चेत् अत्र 7 प्रत्ययाः सन्ति। सुप्, तिङ्, कृत्, विकरण, स्त्री, तदनन्तरं सनादिः, तद्धित, 7 प्रत्ययाः सन्ति। ये सर्वे अपि किमपि विशिष्टकार्यं करोति एव। अत्र सुप्रत्ययः वयं स्वीकुर्मः चेत् सुबन्तं सिद्ध्यति। तादृशं कृत् प्रत्ययः योजयित्वा प्रातिपदिकं सिद्ध्यति। अतः विकरणप्रत्ययः तत् किं करोति इत्युक्ते, विकरणप्रत्ययः परिवर्तनं करोति। कस्य परिवर्तनं करोति? क्रियापदरूपस्य परिवर्तनं करोति। अतः वयं सन्धौ अपि एकं वाक्यम् अस्ति, सन्धिः इत्युक्ते किं? तस्य सरलः उत्तरं किं भवति चेत् वर्णविकारः। वर्णविकारः इत्युक्ते वर्णस्य परिवर्तनं। विकारः विकरणः द्वयमपि परिवर्तनम् इति अर्थे भवति। अतः यः प्रत्ययः क्रियापदरूपस्य परिवर्तनं करोति सः प्रत्ययः विकरणप्रत्ययः। स्पष्टं वा? चैत्रा महोदय? आं भगिनि, धन्यवादः। अतः विकरणप्रत्ययः इत्युक्ते परिवर्तनं करोति। कस्य परिवर्तनं करोति? क्रियापदस्य परिवर्तनं करोति। तादृशं तस्य विग्रहवाक्यं भवति। अस्तु, किमपि अन्य संशयः किमपि अस्ति वा? नो चेत् अग्रे सरेम। अस्तु, कानिचन उपसर्गाः अपि अर्थभेदाः भवति खलु भगिनि? तद् किमर्थं विकरणप्रत्ययः इति न कथ्यते तत्र? किं भगिनि? When we say, when there is an upasarga with the kriya pada, even that changes the meaning of the kriya pada. But why is it not called as a vikarana pratyaya there? न उपसर्गः इति भिन्नः विषयः। अस्तु, ज्ञातं। उपसर्ग, आम्, अत्र उपसर्गः न भवति। केवलं प्रत्ययः एव 7 विधाः सन्ति, तत्र उपसर्गः नास्ति। अतः उपसर्गः केवलं वयं धातोः आदौ भवति इत्येव वयं वक्तुं शक्नुमः। तत् प्रत्ययः नास्ति किल? धातोः परः भवति सः एव प्रत्ययः, किन्तु उपसर्गः धातोः पूर्वमेव भवति। आम्, अस्तु।
अस्तु, अद्य अङ्गं विषये वयं पठिष्यामः। गतवर्गे अपि वयं दृष्टवन्तः, किञ्चिदेव वयं तस्मिन् विषये दृष्टवन्तः। अङ्गं गुणः च। अङ्गम् इत्युक्ते किं? प्रत्ययात् पूर्वं यदस्ति तद् अङ्गम्। उदाहरणार्थं लट्लकारं स्वीकुर्मः। अत्र पठति इति लट्लकाररूपं कथं भवति? पट् इति धातुः, शप् इति विकरणप्रत्ययः, मूलविकरणप्रत्ययः, अकारः विकरणप्रत्ययः, तिप् इति तिङन्तस्य, अतः ति लट्लकारे सर्वेषु लकारेषु ति एव भवति। अतः पट् इति धातुः, शप् इति विकरणप्रत्ययः, तदनन्तरं तिप्, तस्य तिङ् प्रत्ययः ति। ये सर्वे योजयित्वा पठति इति भवति। वादिगणस्य धातुः, पट् धातुः। तत्र एतत् सर्वं वयं जानीमः एव। पट् इति धातुः, शप् इति वादिगणस्य विकरणप्रत्ययः। अत्र पट् शप् इत्यस्य अङ्गम् इत्युक्ते अत्र प्रत्ययः द्वयमस्ति। शप् इति एकः प्रत्ययः अस्ति, तिप् इति एकः प्रत्ययः अस्ति। शप् इति प्रत्ययः स्वीकुर्मः आदौ। तत्र शप् प्रत्ययात् पूर्वं यदस्ति तत्येव शप् प्रत्ययस्य अङ्गम्। सः धातुः अपि, पट् इति धातुः अपि शप् इति प्रत्ययस्य अङ्गम् अपि। तदनन्तरं तिप् प्रत्ययः स्वीकुर्मः। तस्य अङ्गं किं भवति इत्युक्ते पट् योगः शप् द्वयमपि। अतः प्रत्ययात् पूर्वं यदस्ति तत् अङ्गं भवति। शप् प्रत्ययस्य अङ्गं पट्, तिप् प्रत्ययस्य अङ्गं पट् योगः शप्। स्पष्टं वा? अतः प्रत्ययात् पूर्वं यद्यपि भवति तदेव अङ्गम् इति उच्यते। गुणः अङ्गे एव भवति। गुणः, गुणकार्यम् इति कश्चन कार्यमस्ति, तत् कार्यम् अङ्गे एव भवति। अतः पट् धातौ गुणकार्यं भवति। आदौ तस्मिन् विषये वयं पठिष्यामः। एतत् कार्यं बहु मुख्यं कार्यं, प्रमुखं कार्यम्। अङ्गकार्येषु एकं प्रमुखं कार्यं गुणकार्यम्। अत्र गुणः, गुणादेशः अपि उच्यन्ते। इत्युक्ते गुणसन्धिः वा? नो चेत् तत्र कुत्रापि किमपि भेदः अस्ति वा? कोऽपि वक्तुं शक्नोति वा? गुणः, गुणसन्धिः द्वयमपि समानं वा? नो चेत् अत्र किमपि भेदः अस्ति वा? भेदः अस्ति महोदय। भेदः अस्ति, सम्यक्। हम्म। कः भेदः? कः भेदः इति चेत् गुण धातोः धातोः पूर्वपदे विकरणः परिवर्तनं भवति, तदेव गुण। परन्तु गुणसन्धिः पदात् अन्तिमवर्गे वर्गे च वर्गस्य उत्तरपदस्य मेलने गुणसन्धिः भवति। तत्र द्वयोः पदयोः मेलनसमये गुणसन्धिः भवति। सम्यक् सम्यक्। अतः गुणः, गुणसन्धिः द्वयमपि समानं न, अत्र भेदः अस्ति एव। गुणसन्धौ द्वयोः वर्णयोः मेलनेन तृतीयवर्णस्य आदेशः भवति, तत्र निर्माणं भवति, तदेव गुणसन्धिः। उदाहरणं गण इति योगः ईशः। अत्र अकारः अस्ति, ईकारः अस्ति। द्वयोः वर्णयोः स्थाने ए इति आदेशः भवति, सः एव गुणसन्धिः। किन्तु गुणे
केवलम् एकस्य वर्णस्य स्थाने एकः वर्णः आदेशः भवति। गुणसन्धौ द्वयोः वर्णयोः स्थाने एकः वर्णः आदेशः भवति। गुणे केवलम् एकस्य वर्णस्य स्थाने एव आदेशः भवति। उदाहरणम् अत्र गुणः किं किम्? इकारः ईकारः, तस्मिन् स्थाने एकारः आदेशः भवति। उकारः ऊकारः स्थाने ओकारः आदेशः भवति। ऋकारः ऋकारः स्थाने आदेशः भवति। अत्र जि इति भ्वादिगणस्य धातुः, तत्र किं भवति? जि इति धातुः अस्ति, अ इति भ्वादिगणस्य विकरणप्रत्ययः, तदनन्तरं तिङ् प्रत्ययः। अत्र इज् प्लस् इ, तदनन्तरं विकरणप्रत्ययः तिङ् प्रत्ययः अस्ति। ईकारस्य स्थाने एकारः आदेशः भवति। तदनन्तरम् एकारस्य स्थाने ऐ भवति। एचोयवायावः इत्यनेन तत्र ऐ आदेशः भवति। ये योगः अ, अतः ये स्थाने ऐ, अतः एव जयति इति भवति। अतः अत्र अङ्गं जि इति विकरणप्रत्ययस्य अङ्गं, तस्मिन् अङ्गे गुणः भवति, प्रमुखं कार्यं गुणः भवति। तादृशमेव नी धातुः, तत्रापि नयति। नी ई स्थाने अत्र इकारः अस्ति, जि तत्र इकारः, नी तत्र ईकारः अस्ति, अतः ईकारस्य स्थाने एकारः आदेशः भवति। तदनन्तरम् एचोयवायावः इत्यनेन नयति इति भवति। तादृशमेव डी अपि, तत्रापि आदौ गुणः भवति, तदनन्तरम् एचोयवायावः इत्यनेन सन्धिकार्यं भवति इत्यनेन डयते इति भवति। तत्र विकरणप्रत्ययस्य अङ्गं, धातुः एव विकरणप्रत्ययस्य अङ्गं भवति। तत्र अजन्तम् अङ्गं हलन्तम् अङ्गं, भगिनी किमपि संशयः अस्ति वा महोदय? आं भगिनि, पुनरेकवारं वक्तुं शक्यते वा? गुणसन्धौ गुणसन्धिः गुणे भेदः। गुणसन्धिः इत्युक्ते द्वयोः वर्णयोः स्थाने एकः वर्णः आदेशः भवति। गुणः इत्युक्ते केवलम् एकस्य वर्णस्य स्थाने एकः वर्णः आदेशः भवति। अत्र गुणः इत्युक्ते अङ्गे एव भवति। अङ्गम्, अङ्गम् इत्युक्ते प्रत्ययात् पूर्वं यदस्ति, उदाहरणार्थम् अत्र अ इति विकरणप्रत्ययः अस्ति, तस्मात् पूर्वं जि इति धातुः अस्ति, अतः केवलं जि स्थाने गुणः भवति, इकारस्य स्थाने एकारः भवति। अत्र गुणसन्धौ किं भवति? द्वयोः वर्णयोः सन्ति, तत्र गणयोगः ईशः, अकारः ईकारः, द्वयोः वर्णयोः स्थाने एकः वर्णः आदेशः भवति। किन्तु गुणे केवलम् एकः एव वर्णः, तस्मिन् स्थाने इकारस्य स्थाने एकारः आदेशः भवति। महोदय, so the iti the pratyaya कः ना तस्य नाम कः? किं भगिनि? ई प्रत्यय वा? It's not pratyaya, but the धातुः। no जकारः इति धातुः इति स्वरः no swaraha, but from where did it come? I mean there is a sutra, I'm sure, the sutraha asti iti manye, parantu does it have a name or no? I mean,
other than the swara, just like the akaraha, tatra akaraha iti pratyaya iti uchyate. So the ikaraha has a different name other than swara? No. Okay. न महोदय, Okay. इकारः तावदेव, अन्ते इकारः भवति, धातोः अन्ते इकारः भवति, अतः अजन्तदातवः इति उच्यते. Okay. अस्तु, धातुः एव विकरणप्रत्ययस्य अङ्गम् इति दृष्टवन्तः. जि इति धातुः विकरणप्रत्यय अ इत्यस्य अङ्गम्. तत् अजन्तम् अङ्गं हलन्तम् अङ्गम् इति द्विविधा अस्ति. अङ्गे द्विविधा अङ्गं स्तः. उदाहरणार्थं पश्यामः. अत्र सृ योगः शप् योगः तिप् इति अस्ति. सृ इति अङ्गं, शप् इत्यस्य अङ्गम्. अत्र धातोः अन्ते स्वरः भवति चेत् तत् अङ्गम् अजन्तम् अङ्गम् इति उच्यते. यथा जि इति धातुः दृष्टवन्तः, तत्र इकारः अन्ते भवति, तदपि अजन्तम् अङ्गम्. तादृशम् अत्र सृ इति अस्ति, तत्र अपि अन्ते उकारः अस्ति, अतः तस्य नाम अजन्तम् अङ्गम्. ये सर्वे अपि उदाहरणानि सन्ति. जि, डि, सृ, भू, धृ, तृ, ये सर्वे अपि अजन्तम् अङ्गम्. किमर्थं चेत् तेषाम् अन्ते किम् अस्ति? स्वरः अस्ति. अत्र जि धातौ इकारः अस्ति, डि धातौ ईकारः अस्ति, सृ धातौ उकारः अस्ति, भू धातौ ऊकारः अस्ति, धृ धातौ ऋकारः अस्ति, तृ धातौ ऋकारः अस्ति. ये सर्वे अपि स्वराः, अतः तेषां नाम अजन्तम् अङ्गम्. यदा धातोः अन्ते स्वरः इत्युक्ते सर्वेषु धातुषु गुणः न भवति. यदा इकारः ईकारः अस्ति चेत् तस्य स्थाने एकारः इति गुणः भवति. उकारः ऊकारः अस्ति चेत् तस्य स्थाने ओकारः भवति. ऋकारः ऋकारः इति अस्ति चेत् तत्र अर् इति आदेशः भवति. अतः गुणः केवलं ह्रस्व इकारः, दीर्घ इकारः, ह्रस्व उकारः, दीर्घ उकारः, ह्रस्व ऋकारः, दीर्घ ऋकारः एव भवति. अतः तदेव. किमपि संशयः अस्ति वा? एतावता स्पष्टं वा? भगिनी, किन्तु भूधातोः लट्लकाररूपे भवति इति भवति, तद् उकारस्य लोपं करोति तत्र? कुत्र भगिनी? यदि भूधातु स्वीकुर्मः चेत् भूधातु भवति इति तत्र गुणः न भवति. सृ धातु, भूधातु, भूसत्तायां भूधातु अपि गुणः भवति एव किल. ओकारः आदेशः भवति. It is bhu, bho, bhav. Right? भू इति धातु. यथा जि धातौ वयं किं दृष्टवन्तः? अत्र जि धातौ आदौ गुणः भवति, तदनन्तरम् एचोयवायावः इत्यनेन ऐ आदेशः भवति. तादृशमेव भूधातौ किं भवति? उ स्थाने ओकारः आदेशः भवति. तदनन्तरम् एचोयवायावः इत्यनेन अव् इति आदेशः भवति. अतः भवति, भूधातुः भवति इति भवति. अस्तु भगिनि, धन्यवादः. अतः स्वरः अन्ते अस्ति चेत् तत्र इकारः ईकारः उकारः ऊकारः अस्ति चेत् सोपानद्वयं भवति. गुणः अपि भवति, एचोयवायवः इति सन्धिकार्यमपि भवति. किन्तु ऋकारः ऋकारः अस्ति चेत् केवलं गुणः एव भवति. अतः दृश् इति धातुः अस्ति चेत् दृश् न, क्षम्यताम्, तृ इति धातुः अस्ति चेत् तत् ऋकारस्य स्थाने
अर् इति आदेशः भवति, अतः तर् योगः अयोगः ति तरति इति भवति। वयम् अग्रे पश्यामः, चिन्ता मास्तु, सर्वे आगच्छन्ति। अस्तु किन्तु भगिनि। एतत् स्मरन्तु, इकार इकारः उकारः ऊकारः तत्र एव सोपानद्वयम्। ऋकारः ऋकारे केवलम् एकः एव सोपानं, तद् गुणः एव भवति। एचोयवायावः सन्धि कार्यस्य अवकाशः एव नास्ति तत्र। अस्तु, तादृशमेव जि इत्युक्ते जे इति भवति, ढि इत्युक्ते ढे, सृ इत्युक्ते स्रो, भू इत्युक्ते भो, दृ इत्युक्ते दर्, तृ इत्युक्ते तर्। ये सर्वे, क्षम्यतां, ये सर्वे भवन्ति। गुणादेशः अजन्त अङ्गे। अजन्त अङ्गे इत्युक्ते धातौ एव। अत्र उदाहरणं वयं वादिगणस्य एव स्वीकुर्मः। गुणः वादिगणे एव भवति इत्यनेन वयं वादिगणस्य उदाहरणमेव स्वीकुर्मः। अत्र इदानीं वयं दृष्टवन्तः, तदेव किञ्चित् विवरणम् अधिकम् अस्ति, तावदेव। तत्र स्रो इति धातुः शप् ति स्रो, स्रुस्थाने स्रो इति भवति गुणकार्यं। तदनन्तरं स्रव् इति भवति एचोयवायावः इत्यनेन, अनन्तरं स्रवति इति भवति। किमपि संशयः अस्ति वा? तादृशमेव अत्र जयति ढयते इति भवति, तदनन्तरं स्रवति भवति, धरति तरति इति भवति रूपं। लट्लकाररूपम् एतादृशं सिद्ध्यति। सो अजन्तदातवः, वयं धातौ एव दृष्टवन्तः सर्वं कार्यं भवति इति। अत्र धातौ अपि द्विविधा सन्ति। अजन्तदातवः यथा अकारान्त, आकारान्त, इकारान्त, ईकारान्त, उकारान्त, ऊकारान्त, ऋकारान्त, ऋकारान्त, यजन्ताः, ये सर्वे अपि अजन्तदातवः। किन्तु गुणः केवलम् इकारान्तदातौ ईकारान्तदातौ भवति, उकारान्त ऊकारान्तदातौ भवति, ऋकारान्त ऋकारान्तदातौ एव गुणः भवति। अत्र अकारान्तदातवः वादिगणे नास्ति एव, ये सर्वे अपि चुरादिगणस्य दातवः। खत, घन, रच, ये सर्वे चुरादिगणस्य दातवः। अत्र मिश्रणम् अस्ति किञ्चित्, केवलं वादिगणस्य दातवः इति न सन्ति तत्र, तत्र किञ्चित् मिश्रणम् अपि अस्ति। गुणः कुत्र न भवति, इदानीं वयं दृष्टवन्तः गुणः कुत्र भवति इति। गुणः कुत्र न भवति, अकारान्तदातवः, अत्र 97 धातवः चुरादिगणे एव अस्ति, किमपि अन्येषु गणेषु नास्ति। अकारान्तदातवः इत्युक्ते केवलं चुरादिगणे सन्ति। उदाहरणं कत, घन, रच, सूच, दण्ड, वर्ण, ये सर्वे अपि अकारान्तदातवः। किमर्थम् अकारान्त? अन्ते अकारः एव अस्ति। कथ, घन, रच, सूच, दण्ड, वर्ण। आकारान्तदातवः 34 सन्ति। अत्र वादिगणे 9 धातवः सन्ति। पा, घ्रा, ध्मा, स्था, ये सर्वे आकारान्तदातवः। तादृशम् अदादिगणे या, भा, स्ना, क्या, मा। जुहोत्यादिगणे दा, धा, मा। दिवादिगणे
केवलं मा एव एकः एव धातुः अस्ति। क्रयादिगणे अपि द्वयमेव अस्ति, ज्या न्या इति। चुरादिगणे एकः एव धातुः अस्ति, न्या इति। किन्तु क्रयादिगणस्य न्या इत्युक्ते टु नो, जानाति इत्यर्थे भवति, तत्र टु आर्डर् इति अर्थे भवति। चुरादिगणस्य धातुः ज्ञापयति इत्युक्ते प्रेरणार्थे, नो चेत् आज्ञा, तस्मिन् अर्थे भवति। अतः अकारान्तधातौ आकारान्तधातौ गुणः न भवति। किमपि संशयः अस्ति वा? कुत्र some other thing on the pratyay bhavati uktavati some dhatoh ashirling or some other lakara pratyaya bhavati kutra. I didn't get that. न किं लङ्गस्य विधिलिङ्ग, विधिलिङ्ग, आशीर्लिङ्ग। वदतु महोदय, किं? I forget, there was one of them you said some other thing on the pratyaya comes and I missed that. I couldn't hear that, so I forget. Okay, that's okay. I will go through that recording again later. तिङ् प्रत्ययः तत्र ति इति वयं लट्लकारमेव स्वीकृतवन्तः। सर्वेषु लकारेषु ति इत्येव भवति तिङ् प्रत्ययः। वयं लट्लकारम् एव स्वीकृतवन्तः। सर्वे लट्लकारं सम्यक् जानन्ति इति कारणेन केवलं लट्लकारं स्वीकृतवती। अस्तु महोदय। अतः गुणः अकारान्तधातौ आकारान्तधातौ न भवति। तत्र धातुः एव विकरणप्रत्ययस्य अङ्गं भवति इति वयं दृष्टवन्तः। मुद् इति अङ्गं भवति, शप् इति विकरणप्रत्ययस्य अङ्गं मुद् धातुः। किन्तु धातोः अन्ते हलन्तः भवति, अत्र अजन्तः नास्ति। मुद् इति धातुः, तत्र अन्ते दकारः अस्ति, अतः हलन्तधातुः। अतः तस्य नाम हलन्तम् अङ्गम्। यथा अजन्तम् अङ्गम् इति अस्ति, धातोः अन्ते स्वरः भवति चेत् अजन्तम् अङ्गम्, धातोः अन्ते व्यञ्जनम् अस्ति चेत् हलन्तम् अङ्गम्। उदाहरणं पिट्, किट्, मुद्, बुद्, गुष्, कृष्, दृश्, ये सर्वे अपि हलन्तधातवः। सर्वेषु अन्तेषु किम् अस्ति? व्यञ्जनमेव अस्ति। किन्तु हलन्तधातौ उपधावर्णे एव गुणः भवति। उपधावर्णः इत्युक्ते किम्? अन्तिमवर्णात् पूर्वं यः वर्णः अस्ति सः एव उपधावर्णः। अतः उदाहरणार्थं पिट् स्वीकुर्मः। अत्र इप् अस्ति, इकारः अस्ति, इट् अस्ति। इट् इति अन्तिमवर्णः, तस्मात् पूर्वम् इकारः अस्ति, सः एव उपधावर्णः। तत्र एव गुणः भवति। गुणः केवलं स्वरे एव भवति। अत्र अजन्तधातौ स्वरः अन्ते भवति, किन्तु हलन्तधाते उपधावर्णः एव स्वरः अस्ति, उपधावर्णे एव स्वरः अस्ति, अतः तत्र एव गुणः भवति। सर्वदा स्वरे एव गुणः भवति। किन्तु तत्र इकारः अपि ह्रस्वः इकारः एव, उकारः अपि ह्रस्व उकारः एव, ऋकारः अपि ह्रस्व ऋकारः एव। तत्र एव भेदः अस्ति। अजन्तधातौ अजन्त अङ्गे इकारः ह्रस्वः अपि भवति, दीर्घः अपि भवति। उकारः अपि ह्रस्वः अपि भवति, दीर्घः अपि भवति। ऋकारः अपि तादृशमेव। किन्तु हलन्त अङ्गे केवलम् उपधावर्णः ह्रस्व इकारः अस्ति चेत् एकारः भवति, ह्रस्व उकारः अस्ति चेत् ओकारः भवति, ह्रस्व ऋकारः अस्ति चेत्
अर् इति भवति। अतः एव ई स्थाने पिट् इप् ई स्थाने ए इति आदेशः भवति, तदनन्तरं टकारः, अतः पेट् इति भवति। तादृशमेव बुद्, बोध्, कृष्, कर्ष्। किमपि संशयः अस्ति वा? अजन्त अङ्गे कुत्र भवति, हलन्त अङ्गे कुत्र भवति गुणः इति विषये किमपि संशयः अस्ति वा? Bhagini, guna upadhavarana. What does that exactly mean? Upadhavarana. उपधा Instead, इत्युक्ते they could have just अन्तिमवर्णात् पूर्वं यः वर्णः अस्ति सः एव उपधा वर्णः, द लास्ट् बट् वन् लेटर्, okay. पेनाल्टिमेट् लेटर् इति वदामः। आम्, किमपि प्रश्नः अस्ति वा? अग्रे सरेम। गुणादेशः हलन्त अङ्गे धातौ, हलन्त धातौ। अत्र भ्वादिगणस्य धातवः एव वयं स्वीकुर्मः, धातून् स्वीकुर्मः। तत्र इकारस्य स्थाने एकारः, अतः मुद् योगः लट्, मुद् योगः ति, प्रथमसोपानम् एतादृशमेव भवति। तदनन्तरमेव विकरणप्रत्ययः मध्ये भवति। यदा विकरणप्रत्ययः आगच्छति तदा गुणः भवति, झटिति गुणः भवति। अतः इदानीम् अहं स्पष्टं कारणेन एतानि सोपानि लिखितवती। नो चेत् मुद् योगः शप् योगः ति, यदा अकारः आगच्छति तस्मिन् समये एव मुद् मोद् इति भवति। अतः अ इति विकरणप्रत्ययस्य कारणेन एव तत्र गुणः भवति। सो शप् इत्यस्य विकरणप्रत्ययः अकारः, तत्र मुद् मकारः अस्ति, तत्र उकारः अस्ति, तदनन्तरं दकारः अस्ति, तदनन्तरं विकरणप्रत्ययः तिङ्प्रत्ययः अस्ति। ओ स्थाने ओकारः भवति, आदेशः भवति। अत्र उ इत्येव उपधावर्णः, द लास्ट् बट् वन् लेटर्। दकारः अन्तिमवर्णः, तस्मात् पूर्वम् उकारः अस्ति, अतः तस्मिन् स्थाने एव आदेशः भवति, गुणादेशः भवति। अतः उ स्थाने ओ, मोदति इति भवति। तत्र हलन्त धातौ गुणः एव भवति, अत्र एचोयवायावः इत्यस्य अवकाशः एव नास्ति। अतः हलन्त धातौ सरलः एव, केवलं गुणः भवति तत्र उपधावर्णे। किमपि संशयः अस्ति वा? उदाहरणं पेटति, पिट् इति धातुः, तादृशं किट् इति धातुः। पिट् इत्युक्ते शब्दं करोति इति अर्थः। किट् इत्युक्ते पीडयति इति अर्थः, टु फ्रैटन् इति अर्थः। बुद् इत्युक्ते बोधति, तत्सर्वे जानीमः एव, बोधति, वेदति। रुह् इति धातुः रोहति, आरोहति, अवरोहति। आरोहति इत्युक्ते अत्र कर्णाटिक् मध्ये अपि अस्ति किल, कर्णाटिक् म्यूसिक् मध्ये अपि गीतमपि तत्रापि आरोहणम् अवरोहणम् इति। तदनन्तरं कृष् इति धातुः कर्षति इति भवति, दृश् इति धातुः दर्शति इति भवति। किमपि संशयः अस्ति वा? Bhagini, So, Krid, go ahead, Mahodaya. yeah, so mud plus a plus t, shapka a is there. So what happens to that a in the next? तदेव तिष्ठति। तदनन्तरं मोद् दकारः इद् प्लस् दा इति भवति। No, तदनन्तरं the previous one. Mud plus shap plus t, and then shap we use a there. So you have mud plus a plus t. What happens to that a in the next? This a only, right? Yeah. Etadeva kila.
आम्, आम्। तदेव तत्र भवति किल, अग्रिमसोपाने अपि अस्ति। प्लस् केवलं मुद्दि एव तत्र अहं अच्छा अच्छा आम् भगिनि, छेदं आम् भगिनि, कृतवती। आम् अत्र अवगतम्। विकरणप्रत्ययः तिङ् प्रत्ययः किमपि न भवति, तत्र आदौ गुणकार्यमेव भवति। अतः उकारस्य स्थाने ओकारः इति गुणः भवति, तदनन्तरं योजयतु सर्वे अपि, मोदति इति भवति। महोदय, आ सो अकृ धातुः बादिगणे न अस्ति, इट्स् बट् सो गुणः भवति अन्यगणेषु अपि। अन्यगणेषु अपि भवति, किन्तु आदौ वयं सर्वे अपि ज्ञास्यामः चेत् किञ्चित् भ्रमः भवति इति कारणेन वयं शनैः शनैः वयं ज्ञास्यामः। अन्येषु गणेषु अपि भवति, किन्तु द्वादिगणे एव अधिकतया धातवः सन्ति, अतः अहं द्वादिगणः आदौ स्वीकृतवती। So no ऋकारान्त धातवः द्वादिगणे न सन्ति। ऋकारान्तदातवः न एव इति चिन्तयामि अहम्। ओके, अस्तु अस्तु महोदय। अत्र आगच्छति तस्मिन् विषये। अत्र अदुपदा इत्युक्ते अत् उपदावर्णः भवति। अत् इत्युक्ते केवलं ह्रस्व अकारः इति अर्थः। केवलं ह्रस्व अकारः इत्युक्ते अत्। व्याकरणे अत् इति कुत्रापि सन्ति चेत् तत् किं सूचयति? केवलं ह्रस्व अकारः अस्ति इति सूचयति। अतः दीर्घाकारस्य कार्यं किमपि नास्ति, दीर्घ अकारः न भवति इति। अतः उपदावर्णः अदुपदा इत्युक्ते केवलं ह्रस्व अकारः। तादृशम् इदुपदा इत्युक्ते केवलं ह्रस्व इकारः। उदुपदा इत्युक्ते केवलं ह्रस्व उकारः। ऋदुपदा इत्युक्ते केवलं ह्रस्व ऋकारः। अन्ये सन्ति, यथा आकारान्तः, उपदावर्णः आकारान्तः अस्ति चेत् काद्, क्रीड्, ऊह्, कृत्, येषु सर्वेषु अपि किमपि परिवर्तनं न भवति, गुणकार्यमेव न भवति तत्र। तादृशम् अदुपदा अपि किमपि गुणकार्यं न भवति एव, केवलं इकारः उकारः ऋकारः उपदावर्णे अस्ति चेत् तेषामेव गुणः भवति। किमपि संशयः अस्ति वा? किमपि संशयः अस्ति चेत् पृच्छन्तु। स्पष्टं वा एतावता? अग्रे सरेम वा? आं भगिनि। आं महोदय। धन्यवादः। अत्र एषु सर्वेषु अपि गुणः न भवति, परिवर्तनं किमपि न भवति। पट् इति धातुः केवलं विकरणप्रत्यय तिङ् प्रत्यय योजयित्वा पठति इति भवति। तादृशमेव कादपि, क्रीड्, कूज्, ये सर्वे अपि किमपि परिवर्तनं न भवति, गुणकार्यं न भवति इति कारणेन। अतः अजन्तदातवः इत्युक्ते अन्ते, धातौ अन्ते इकारः ईकारः उकारः उकारः ऋकारः ऋकारः अस्ति चेदेव गुणः भवति। तादृशं हलन्तदातौ उपदावर्णः ह्रस्व इकारः ह्रस्व उकारः ह्रस्व ऋकारः अस्ति चेदेव गुणः भवति। अन्ये स्वरेषु गुणः न भवति। तावदेव। अत्र तिङ् प्रत्ययस्य अङ्गं
पश्यामः। आदौ वयं विकरणप्रत्ययस्य अङ्गं दृष्टवन्तः। बट् धातौ विषये दृष्टवन्तः, अजन्तदातवः, हलन्तदातवः इति। इदानीं तिङ् प्रत्ययः, तस्मात् पूर्वम् अपि यद् अस्ति तदपि अङ्गम् एव। अतः पट् योगः शप् तिप् इत्यस्य अङ्गम्। अत्र विकरणप्रत्ययः शप् इति अस्ति। तस्य विग्रहवाक्यं तत्र यः प्रत्ययः तिङन्तस्य क्रियापदरूपस्य परिवर्तनं करोति सः विकरणप्रत्ययः इति। अत्र विकरणप्रत्ययः द्विविधाः सन्ति। गणनिमित्ताः लकारनिमित्ताः इति। गणनिमित्ताः इत्युक्ते दशगणानां विकरणप्रत्ययाः। वयं पठितवन्तः किल, शप् इति द्वादिगणस्य विकरणप्रत्ययः, श्यन् इति दिवादिगणस्य, श्नु इत्युक्ते स्वादिगणस्य, श इत्युक्ते तुदादिगणस्य। ये सर्वे गणविकरणप्रत्ययाः। प्रत्येकस्मिन् गणे प्रत्येकस्य विकरणप्रत्ययः सन्ति इति अर्थः। क्षम्यताम्। इदानीं विकरणप्रत्ययाः वयं द्विविधाः इति ज्ञातवन्तः। गणनिमित्ताः विकरणप्रत्ययाः चतुर्षु लकारेषु भवति। लट्, लोट्, लङ्, विधिलिङ्। ये चतुर्षु लकारेषु अपि गणनिमित्तविकरणप्रत्ययाः एव भवन्ति। अतः यथा वयं लट् दृष्टवन्तः, द्वादिगणस्य विकरणप्रत्ययः, दिवादिगणस्य, तादृशमेव लोट् अपि भवति, तादृशमपि लङ् अपि भवति, तादृशम् एव विधिलिङ् अपि भवति। प्रत्यस्मिन् गणस्य विकरणप्रत्ययः कः इति अतः अस्माभिः ज्ञातव्यम्। तद्विषये सम्यक् जानाति चेतेव वयं कर्तुं शक्नुमः। लट् लकाररूपं किं, लोट् लकाररूपं किम्, एतत् सर्वं वयं कर्तुं शक्नुमः। अत्र लकारनिमित्ताः इत्यपि विकरणप्रत्ययः अस्ति। अन्ये लकाराः, एतत् चतुर्षु लकारं विहाय अन्ये लकाराः सन्ति किल, तत्सर्वं। लुट्, तस्य विकरणप्रत्ययः तास्। लृट्, लृङ्, तस्य विकरणप्रत्ययः स्या। गणस्य विकरणप्रत्ययस्य ज्ञानं तत्र न आवश्यकम्। वयं सर्वे लृट् लकारः सम्यक् जानीमः। अतः एकम् उदाहरणं पश्यामः। स्या इति लृट् लकारस्य विकरणप्रत्ययः। अतः केवलं सर्वेषु धातुषु स्या इति योजनीयं, तावदेव। तत्र द्वादिगणस्य धातुः वा दिवादिगणस्य धातुः वा एतत् सर्वं वयं न चिन्ता कुर्मः। केवलं स्या इति विकरणप्रत्ययः सर्वेषु धातुषु योजयित्वा लृट् रूपं सिद्ध्यति। उदाहरणार्थं दा इति धातुः, तत्र स्या इति योजयित्वा तिङ् प्रत्ययः ति इति योजयित्वा दास्यति इति भवति। केषुचित् धातुषु लृट् लकारे स्या स्थाने श्या इति आदेशः भवति, इडागमः अपि भवति। अतः एव पट् इति धातुः स्या योगः ति इत्येव आदौ भवति, तदनन्तरं स्या स्थाने श्या इति आदेशः भवति, तत्र इडागमः अपि भवति इति कारणेन पठिष्यति इति भवति। अतः लृट् लकारः सरलः विषयः। तत्र वयं वादिगणस्य विकरणप्रत्ययः कः, दिवादिगणस्य कः, चुरादिगणस्य कः इति न चिन्तनीयं। केवलं स्यात् धातु विकरणप्रत्ययः स्वीकृत्य सर्वेषु धातुषु योजयित्वा लृट् लकार क्षम्यतां सिद्ध्यति। तत्र उदाहरणार्थं वयं तुदादिगणस्य धातुः लिक् स्वीकुर्मः। लट् लकारे लिखति इति भवति, किन्तु लृट् लकारे लेखिष्यति इति भवति।
अत्र लिक् इति धातुः तुदादिगणस्य धातुः गुणः न भवति एव। कुत्र? लट् लकारे, लोट् लकारे, लङ् लकारे, विधिलिङ् लकारे यत्र गणनिमित्त विकरणप्रत्ययाः सन्ति तत्र लिक् इति धातुः तुदादिगणस्य धातुः इत्यनेन तत्र गुणः न भवति, किन्तु ऋट् लकारे तादृशं नास्ति। तत्र यद्यपि तत्र यत्र कुत्रापि तत्र उपधावर्णः इकारः अस्ति चेत् तस्य गुणः भवति, अतः लिखति लेखिष्यति इति भवति। तादृशं श्रु धातुः स्वीकुर्मः चेत् श्रु इति श्रो इति भवति, श्रोष्यति। अतः ऋट् लकारे केवलं स्या एव सर्वेषु धातुषु वयं योजयामः, तदनन्तरं तत्र सर्वेषु धातुषु गुणः भवति, तत्र गणस्य चिन्तनमेव मास्तु। लिखति इति धातुः लेखिष्यति इति भवति, क्षिपति इति क्षेपिष्यति इति भवति, नयति नेष्यति नी धातुः नेष्यति इति भवति, तादृशं ऋट् लकारे भवति। एतत् केवलं जानन्तु, अहं केवलं ज्ञानार्थं तत्र दृष्टवती तावदेव। अतः लट् लोट् लङ् विधिलिङ् ये सर्वे गणनिमित्ताः विकरणप्रत्ययाः तत्र सन्ति, 10 गणाः सन्ति लट् लकारे, लोट् लकारे, लङ् लकारे, विधिलिङ् लकारे, अतः 10 विकरणप्रत्ययाः अपि तत्र भवति। किन्तु ऋट् लकारे लकारनिमित्तविकरणप्रत्ययः स्या इत्येव योजनीयं। स्या इत्येव सर्वेषु धातुषु ऋट् लकारे भवति। कुत्रचित् स्या इति दृश्यते, कुत्रचित् श्या इति दृश्यते, तदनन्तरम् इडागमः अपि केषुचित् धातुषु भवति। किमपि संशयः अस्ति वा? स्पष्टं वा? स्पष्टमेव महोदय। सो तत्र स्मरणीयम् इति इडागमधातुः the set and it आम् आम् सत्यम्। इडागमः अत्र द्वयम् आवश्यकं, प्रत्ययः अपि इडागमः भवति वा इति द्रष्टव्यं, तदनन्तरं धातुः अपि इडागमस्य धातुः वा, सेट् धातौ नो चेत् वेट् धातौ एव इडागमः भवति, अनिट् धातौ न भवति इडागमः। अतः तस्मिन् विषये अपि किञ्चित् अवधेयं दातव्यम्। किमपि संशयः अस्ति वा? अतः अत्र एतदेव अस्माभिः स्मर्तव्यं। लट् लोट् लङ् विधिलिङ् गणनिमित्तः, लृट् लकारः लकारनिमित्तः, तावदेव। अत्र वयं जानीमः ये सर्वे 10 गणाः सन्ति, विकरणप्रत्ययस्य मूलरूपम् अस्ति, तदनन्तरं विकरणप्रत्ययः अपि अस्ति। तत्र यद्यपि तत्र पीतवर्णे अस्ति, तत्र पश्यन्तु, द्वादिगणः तस्य विकरणप्रत्ययः अकारः, दिवादिगणः तस्य विकरणप्रत्ययः यकारः, तुदादिगणस्य विकरणप्रत्ययः अकारः, चुरादिगणस्य विकरणप्रत्ययः अय। अत्र सर्वेषु इत्युक्ते वादि दिवादि तुदादि चुरादि, तेषु विकरणप्रत्ययेषु अन्ते अकारः श्रूयते। आ इति अस्ति वादिगणे, यकारः इ, यकारः योगः अकारः, अतः आ इति अस्ति अन्ते। तुदादिगणे अकारः एव अस्ति, चुरादिगणे अय, आ योगः यकारः योगः अकारः, तत्रापि आ अस्ति अन्ते। अतः एतद्विषयं वयम् अनन्तरं पश्यामः। अतः किं भवति, तत्र इदानीम् आगमिष्यामः। पूर्वं वयं विकरणप्रत्ययस्य विषये किञ्चित् विषयः दृष्ट्वा इदानीं पुनः
पट् योगः शप् इति प्रत्ययः इति अङ्गं तिङन्तस्य अङ्गं तत्र पट इति वादिगणस्य धातुः तत्र किमर्थं पट इति भवति चेत् पट् योगः विकरणप्रत्यय अतः पट इति भवति अङ्गं तादृशं दिवादिगणस्य विकरणप्रत्ययः यकारः कुप् योगः य कुप्य तुदादिगणस्य धातुः नुद् तुदादिगणस्य विकरणप्रत्यय अकारः अतः नुद् योगः अनुद चुरादिगणस्य धातुः कत् तस्य विकरणप्रत्ययः अय अतः कत् योगः अय कथय ये सर्वे अपि अदन्तम् अङ्गम् इति उच्यते अङ्गम् अदन्तम् अङ्गम् इत्यपि अस्ति अनदन्तम् अङ्गम् इत्यपि अस्ति यथा वयं विकरणप्रत्ययः द्विधा अस्ति इति दृष्टवन्तः तादृशम् अङ्गे अपि अदन्तम् अङ्गम् अनदन्तम् अङ्गम् इत्यपि अस्ति अदन्तम् अङ्गम् इत्युक्ते वादिगणे दिवादि तुदादि चुरादि सर्वेषु अङ्गम् अकारः अस्ति अन्ते पठ कुप्य नुद कथय अकारः श्रूयते अन्ते अतः अत् अन्तम् अङ्गम् अदन्तम् अङ्गम् अत् इत्युक्ते ह्रस्व अकारः इति सूचयति ह्रस्व अकारः अन्ते भवति अङ्गस्य अन्ते अतः ये सर्वे अपि अदन्तम् अङ्गम् Don't we have to specify, Mahodaya? Don't we have to specify that this the lakara pratyayasya or tingandasya angam, otherwise we will get confused between the gana pratyayasya angam versus, tingandasya angam. Don't we have to keep that in mind? Just angam means it could be either one of them, right? So, right, so we have to... अत्र अङ्गम् इति विषयः विकरणप्रत्ययस्य विषये आदौ भवति अत्र विकरणप्रत्ययस्य अङ्गम् इति भवति तदनन्तरं तिङन्तस्य अङ्गम् इति भवति किन्तु अत्र वयं गणेषु ये गणाः अदन्तं भवति अत्र 10 गणेषु 4 गणाः अदन्तं भवति किमर्थम् अतः एतत् अदन्तम् इत्युक्ते तत्र गणस्य विषये इति वयं स्मर्तव्यं गणस्य विषये प्राधान्यतया गणस्य विषये इति अस्माभिः स्मर्तव्यम् गणस्य विषये नो चेत् अहं शीर्षः मध्ये किञ्चित् परिवर्तनं करोमि एतद् किमपि क्लेशः भवति चेत् अहम् अदन्तं केवलम् अनदन्तम् इति एव सूचयामि तत्र अङ्गम् इति अहं निष्कासयामि अतः अदन्तम् इत्युक्ते गणाः ये गणाः अन्ते अकारः श्रूयते अङ्गस्य अन्ते अकारः श्रूयते ते गणाः अदन्तम् गणप्रत्ययस्य योजनात् परम् अनन्तरं रूपं भवति दट् इस् अदन्त हियर् गणप्रत्ययस्य योजनानन्तरं दिस् रूपः भवति तत् रूपं भवति अत्र विकरणप्रत्ययः अस्ति किल गणविकरणप्रत्यय योजनानन्तरम् अत्र वादिगणः तत्र गणविकरणप्रत्ययः योजयित्वा रूपं सिद्ध्यति तस्य रूपे अकारः अतः वादिगणे अपि तादृशमेव अस्ति दिवादिगणे अपि तादृशमेव तुदादिगणे चुरादिगणे अपि अतः ये 4 गणाः अदन्तम् इति उच्यते अन्ये गणाः सर्वे अपि अनदन्तम्
जुहोत्यादि गणं विहाय अन्ये गणाः सर्वे अपि अनदन्तं। केवलं जुहोत्यादिगणः अभ्यस्तम् इति उच्यते। तस्मिन् विषये किमर्थं जुहोत्यादिगणः अभ्यस्तम् इति विषये अनन्तरम् अग्रिमवर्गे वयं पश्यामः। इदानीं केवलं जानन्तु चत्वारः गणाः अदन्तम् इति उच्यन्ते। अन्ये गणाः जुहोत्यादि विहाय अन्ये गणाः सर्वे अपि अनदन्तम् इति उच्यते। किमर्थम् अनदन्तम् इत्युक्ते तत्र नास्ति, तत्र अन्ते किम् अस्ति, विकरणप्रत्ययः। अत्र अदादिगणे विकरणप्रत्ययः एव नास्ति। जुहोत्यादि किञ्चित् भिन्नकार्यं भवति, अतः इदानीं वयं न तस्मिन् विषये चर्चां कुर्मः। स्वादिगणे नु इति विकरणप्रत्ययः भवति, तत्र गुणः भवति इत्यनेन नो इति अस्ति, अन्ते अकारः नास्ति। रुदादिगणे न अस्ति, किन्तु न मध्ये भवति, धातोः मध्ये भवति, अन्ते न भवति, अतः तदपि अनदन्तम् एव। तनादिगणे उकारः अस्ति, गुणः भवति ओकारः, यद्यपि भवतु तत्र अकारः नास्ति, अतः अनदन्तम् एव। क्रयादिगणे आकारः अस्ति अन्ते, अतः एव नाम अदन्तम्। अत्र स्पष्टं भवति, अत्र अदन्तम् इत्युक्ते अत् अन्तम्, केवलं ह्रस्व अकारः अन्ते भवति चेत् अदन्तम् इति। अतः क्रयादिगणे आकारः अस्ति, अकारः न, ह्रस्वाकारः नास्ति, अतः तदपि अनदन्तम्। अत्र जुहोत्यादि भिन्नकार्यं भवति, अतः अभ्यस्तम् इति उच्यते। तस्य नाम, तस्य गणस्य नाम अभ्यस्तम् इति भवति। अत्र चुरादिगणे निच् केवलं शप् इति विकरणप्रत्ययः न, तत्र निच् प्रत्ययः अपि अस्ति। अत्र नकारस्य चकारस्य लोपः भवति इत्यनेन निच् प्रत्ययस्य प्रत्ययः इत्युक्ते इकारः एव। तादृशमेव शप् अपि शकारः पकारस्य लोपः भवति, केवलम् अकारः अवशिष्यते। अतः इ योगः अ, इ स्थाने ए आदेशः भवति, गुणः भवति, अतः द्वादिगणे अपि गुणः भवति, चुरादिगणे अपि गुणः भवति। प्रथमः गणः, अन्तिमगणः, द्वयोः गणस्य विकरणप्रत्ययः अन्ते अकारः अस्ति। शप् इति विकरणप्रत्ययः, मूलविकरणप्रत्ययः शप्, अतः गुणः भवति। शप् इति द्वादिगणे अपि अस्ति, शप् इति चुरादिगणे अपि अस्ति, अतः गुणः भवति। प्रथमगणे अपि भवति, अन्तिमगणे अपि भवति। अतः इ स्थाने ए इति गुणः आदेशः भवति, तदनन्तरम् एचोयवायावः इत्यनेन ऐ इति आदेशः भवति। अतः एव ऐ योगः अ, अय इति भवति। विकरणप्रत्ययः अय, चुरादिगणस्य विकरणप्रत्ययः अय इति। किमपि संशयः अस्ति वा? एतावता स्पष्टं वा? किमपि संशयः अस्ति? प्रथमवारं भ्रमः एव भवति, चिन्ता मास्तु। एकवारं स्लैड्स् पुनः एकवारं पश्यन्ति चेत् सर्वं स्पष्टं भवति, अतः चिन्ता मास्तु। प्रथमवारं बहवः विषयाः सन्ति, तत्र किञ्चित् भ्रमः भवति एव। एकवारं द्विवारं दृष्ट्वा स्पष्टं भवति। किमपि संशयः? अस्तु, अत्र गच्छति। चिन्ता मास्तु। वयं यदा अभ्यासं कुर्मः तस्मिन् समये स्पष्टं भवति। सर्वदा वयं व्याकरणं सर्वं ज्ञात्वा वयं कर्तुं न शक्नुमः, किन्तु एतत् मुख्यः विषयः इति कारणेन अहं दृष्टवती। अहमपि आदौ चिन्तितवती, एतत् सर्वम् आवश्यकं वा, भ्रमः भवति इत्येव अहमपि चिन्तितवती।
किन्तु गणस्य विषये एतद् आवश्यकम् एव। एतद् ज्ञात्वा एव वयम् अग्रे गन्तुं शक्नुमः। नो चेत् वयं यदा आम् एतस्य प्रयोजनं किम्? I mean, in regular Sanskrit. This is अत्र धातुः कथं भवति इति ऊहं कर्तुं शक्नुमः। अत्र यदा वयं भूधातुः पश्यामः चेत् तत्र किमर्थं तत्र भवति इति भवति, नुद् इति धातुः किमर्थं नुदति इत्येव भवति। अत्र धातुज्ञानं, धातूनां परिचयः तावदेव। गणस्य ज्ञानं विकरणप्रत्ययस्य एतत् सर्वम् आवश्यकम् एव। यदा वयं लट्लकाररूपं लोट्लकाररूपम् एतत् सर्वं तस्यापि टाब्लर् कालम् अस्ति, अग्रिमसप्ताहे तद् दृष्ट्वा स्पष्टं भवति। अतः अकारः इति विकरणप्रत्ययः अस्ति चेत् सर्वेषु लकारेषु अपि विकरणप्रत्ययः तस्य भवति। यथा लट्लकारे भवति तादृशं लोट्लकारे अपि भवति, तादृशं लङ्लकारे अपि भवति। तत्सर्वं अतः the gana vikarana pratyayaha api the prayojanam eva is to construct a word actually. I mean, so we will know when we are writing. Then we, आजन्तधातौ हलन्तधातौ विषयः ज्ञास्यामः चेत् तत्र निजन्ते अपि तस्य प्रासक्तिः अस्ति। केवलम् अत्र नास्ति, अत्र गुणः इत्युक्ते सर्वत्र भवति। अतः निजन्ते अपि वयं सरलेन ज्ञातुं शक्नुमः किमर्थं निजन्तम् एतादृशं भवति, किमर्थं हलन्तधातौ एव एतादृशम् अस्ति, अजन्तधातौ एतादृशं भवति। एतत् सर्वं तत्रापि, अतः गुणः इति मुख्यः विषयः, गुणकार्यं, तस्य प्रयोजनं निजन्ते अपि भवति। तस्य प्रयोगः तत्रापि अस्ति। यदा स्या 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 वा श्या वा इडागमस्य effect, right? So we will know that too. अत्र वयम् इदानीं वयम् अवगन्तुं शक्नुमः किमर्थं लृट्लकारे सर्वत्र स्या एव श्रूयते, नो चेत् श्या एव श्रूयते, किमर्थं तत्र अन्ये किमपि विकरणप्रत्ययः न भवति मध्ये। एतत् ज्ञात्वा वयम् अवगन्तुं शक्नुमः। अतः व्याकरणदृष्ट्या एतत् सर्वम् आवश्यकम् एव। स्लैड् एकवारं पश्यन्तु सर्वे, तदनन्तरं स्पष्टं भवति। किमपि संशयः अस्ति चेत् पृच्छन्तु, सिग्नल् मध्ये पृच्छन्तु, नो चेत् ईमेल् अपि प्रेषयन्तु। कोऽपि अभ्यासवर्गं चालयितुम् इच्छति वा? कोऽपि कर्तुं शक्नोति वा? समयः नास्ति महोदय। अस्तु। See, we have to go for the the Kovida class, and then there is an Abhyasa Varga for the Kovida, and then this class.